नमो नमः। नमो नमः। नमो सर्वेषां नमः आचार्य। हार्दं स्वागतम्। नमो नमः। केन्द्रीय संस्कृत विश्वविद्यालय द्वारा संचालितम् अनौपचारिक संस्कृत शिक्षण केंद्र तस्य संस्कृत भाषा दक्षता पाठ्यक्रमः अत्र उपस्थिताः भवन्तः सर्वे भवतां सर्वेषां हार्दं स्वागतम्। नमो नमः। नमो नमः। स्वागतम्। संस्कृत भाषा दक्षता पाठ्यक्रमः किंचित परिचयं वदामि, किंचित भूमिकां वदामि, अनन्तरम् अग्रे चलामः। मम ध्वनिः स्पष्टः अस्ति खलु? आम् आचार्य। सर्वे संस्कृत भाषा प्रमाणपत्र पाठ्यक्रमस्य परीक्षाम् उत्तीर्णवन्तः खलु? आम्। आम्। सुन्दरम्। कोऽपि अनुत्तीर्णः तु नास्ति? न। अस्तु। अधुना ज्ञानं भवति उत्तीर्णः वा अनुत्तीर्णः। गतवर्गे गतवर्षे गतसत्रे वयं किं किं पठितवन्तः इति स्मरन्ति वा? आम् महोदय। आम् महोदय। दक्षता पाठ्यक्रमः अस्ति, तर्हि प्रमाणपत्र पाठ्यक्रमस्य स्मरणम् आवश्यकम्। आम्। अक्षय महोदय एकटा स्क्रीनशॉट स्वीकरोतु वर्गस्य सर्वेषाम्। आम् महोदय स्वीकरोमि। संस्कृत भाषा दक्षता पाठ्यक्रमः अस्ति, तर्हि प्रमाणपत्र पाठ्यक्रमे वयं किं किं पठितवन्तः इति स्मरन्ति खलु? आम् महोदय। आम् सर्। दक्षता पाठ्यक्रमः, दक्षता इत्युक्ते किं जानन्ति वा? जो भी कार्य करे उसमें दक्षता रहनी चाहिए। निपुणता। हाँ, दक्षः, दक्ष इत्युक्ते निपुणः, निपुणता। गतवर्षे विगत सत्रे इत्युक्ते संस्कृत भाषा प्रमाणपत्र पाठ्यक्रम वर्षे वयं संस्कृत भाषायाः प्रारंभिकं ज्ञानं प्राप्तवन्तः। प्रारंभिकः अभ्यासः सम्भाषणस्य अभ्यासं कृतवन्तः। अस्माकं सम्मुखे अस्माकं परितः अस्मान् परितः यत् किमपि अस्ति तेन सह अथवा तस्य माध्यमेन परस्परं संस्कृतेन सम्भाषणं कथं भवति, परस्परं संस्कृतेन व्यवहारः कथं भवति इति वयं ज्ञातवन्तः, अवगतवन्तः, पठितवन्तः। सत्यं खलु? आम्। एषः प्रारम्भिकः वर्गः अस्ति, ट्रायल वर्गः अस्ति, डेमो वर्गः अस्ति। अद्य वयं सर्वेषाम् अनुकूलता प्रतिकूलता विषये पश्यामः। अतः एकक्षणम्। अतः अद्य केवलं वयं प्रारम्भिकं किञ्चित् परिचयं प्राप्नुमः। कदाचित् एतस्य वर्गस्य वयं पुनरावर्तनं यदि आवश्यकं तर्हि कुर्मः। आवश्यकं तर्हि पुनरावर्तनं कुर्मः, नास्ति तर्हि अद्य केवलं परिचय अनुकूलता प्रतिकूलता विषये कुर्मः। अस्तु, यदि वयं दक्षता पाठ्यक्रमे प्रवेशम् इच्छामः तर्हि
प्रमाणपत्र पाठ्यक्रमे यत् यत् वयं पठितवन्तः, यं यं पाठ्यबिन्दुं वयं पठितवन्तः, यं यं विषयं वयं पठितवन्तः तं स्मरामः न वा इति परीक्षणम् आवश्यकम्। सत्यं खलु? आम्। हाँ। भवन्तः चाणक्य इति धारावाहिकं दृष्टवन्तः वा? चाणक्य इति धारावाहिकम् आगच्छति, दृष्टवन्तः वा? न। अस्तु, न दृष्टवन्तः। अहं वदामि, तत्र सिकंदर महान इति नाम सर्वे श्रुतवन्तः खलु? अलेक्जेंडर। आम् सर्। हाँ, तर्हि सः कस्मात् देशात् आगतवान् जानन्ति वा? ग्रीस् देशात्। यूनान्तः। ग्रीस्, यूनान्। यूनान् देशतः सः आगतवान्। संपूर्ण विश्वे स्वस्य विजयस्य निमित्तं सः भ्रमणं करोति, विजययात्रां करोति। सर्वान् पराजयितुं सः सशस्त्र सेनां स्वीकृत्य युद्धं करोति। विश्वस्य अधिकाः प्रदेशाः, अधिकानि राष्ट्राणि तस्य अधीनं गतानि, तस्य अधीनतां स्वीकृतवन्तः। अधिकांशः राजानः तस्य वशीभूताः अभवन्, पराजिताः अभवन्। एवं कृत्वा सः भारतं प्रति अपि युद्धनिमित्तं प्रयाणं करोति। भारतं यदा सः आगच्छति तस्मात् पूर्वं सिकंदर अस्ति, तस्य संस्कृत नाम अलक्ष्येन्द्र इति वक्तुं शक्नुमः। अलेक्जेंडर इति अस्ति, अलक्ष्येन्द्र, लक्ष्येन्द्रः, अलक्ष्येन्द्रः। अलक्ष्येन्द्रः यदा भारतदेशम् आगच्छति तदा तस्य गुरुः सुकरातः, सोक्रेटिस् इति नाम, सुकरातः वदति, भवान् भारतं गच्छति तर्हि भारतदेशात् ये विद्वांसः सन्ति, भारतदेशे ये ऋषयः सन्ति, तेषां ऋषीणां ज्ञानं भारतदेशात् मम कृते आनयतु, तेषां ऋषीणाम् उपदेशान् मम कृते आनयतु गुरुदक्षिणारूपेण। अलेक्जेंड्रः आम् इति वदति, सः भारतम् आगच्छति। अत्र द्विविधा प्रतिक्रिया अस्ति जनानाम्। एकम् अस्ति सः भारतदेशे प्रवेशम् एव न प्राप्तवान् इति। भारतदेशस्य राजानः बहु वीराः आसन्, संघर्षवीराः, अतः तस्य अत्र प्रवेशः न अभवत्, सः पलायितवान् भारतदेशात् बहिः। किन्तु केचन इतिहासकाराः वदन्ति सः अत्र आगतवान्, प्रवेशं प्राप्तवान् मगध समीपे। तदानीम् अफगानिस्तान पर्यन्तं भारतदेशस्य सीमा आसीत्। तर्हि तत्र अफगानदेशः अपि भारतस्य सीमा उपरि आसीत्, सीमा अन्तः अपि आसीत्, कश्चन भागः कश्चन बहिः आसीत्। तर्हि तत्र ये राजानः आसन् ते किञ्चित् पराजिताः अभवन्। अग्रे आगते पौरशः इति एकः राजा। तर्हि सः तस्य अधीनतां न स्वीकृतवान्, किन्तु तस्य पुत्रः अधीनः अभवत्। यदा सः भारतं प्रति आगच्छति तर्हि आचार्यः चाणक्यः स्वस्य सेनां सिद्धां करोति, तस्य निवारणाय, दूरं कर्तुं, भारतदेशे प्रवेशं निवारयितुं। तस्मिन् समये सः एकं राजानं पृच्छति यद् अहम् अत्र आगतवान् अस्मि, किन्तु मम गुरुः अस्ति, तस्य कृते अहं भारतदेशस्य यः श्रेष्ठः यतिः अस्ति, सन्यासी अस्ति, तस्य दर्शनं कर्तुम् इच्छामि, तस्मात् उपदेशं स्वीकर्तुम् इच्छामि। तस्मात् इति का विभक्तिः स्मरन्ति वा? पंचमी विभक्ति। पंचमी एकवचनं। किमर्थं पंचमी? यस्मात् विद्याध्ययनं करोमि तत्र पंचमी भवति। पठामि, अहम् आचार्य महोदयात् पठामि, शिक्षकात् पठामि, अहम् आचार्यात् उपदेशं स्वीकरोमि।
उपदेशं प्राप्नोमि। उपदेश पठन अत्र पंचमी विभक्तिः भवति, एतत् स्मरणीयं। तर्हि सः वदति यदा सः आगच्छति अत्र भारतं प्रति तावत् पर्यन्तम् अन्य राष्ट्राणि पुनः पुनः किं कुर्वन्ति? तस्य पराधीनतां त्यजन्ति, ते पुनः स्वतन्त्राः भवन्ति। तर्हि एकः यतिः यदा मिलति तदा सः तं पृच्छति अहं विश्वविजयी भवितुम् इच्छामि, किं करवाणि? अहं विश्वविजेता भवितुम् इच्छामि, संपूर्ण विश्वे मम साम्राज्यम् इच्छामि, अहं किं करवाणि? तर्हि ऋषिः एकं चर्म आनेतुं वदति। चर्म जानन्ति खलु? आं महोदय। चमड़ा चमड़ा चमड़ा, किसी प्राणी का, मृत प्राणी का चमड़ा। सः तम् अत्र प्रस्तारयति, भूमि उपरि स्थापयति। चर्म पुरातनम् अस्ति, मृगस्य अस्ति अथवा पशु कस्यचित् पशोः अस्ति, तर्हि सः तत्र स्थापयति। ऋषिः तस्य उपरि तिष्ठति, अग्रे गच्छति तर्हि पृष्ठतः चर्म उपरि भवति, अत्र आगच्छति चेत् अत्र। तर्हि सः एतेन प्रात्यक्षिकमाध्यमेन दर्शयति, प्रत्यक्ष क्रिया द्वारा दर्शयति यत् एतत् साम्राज्यम् अस्ति, अत्र शक्तेः प्रबलता भवति। भवान् यत्र गच्छति तत्र जनानां शक्तिः न्यूना अस्ति, तर्हि ते अधः गच्छन्ति। किञ्चित् शक्तिं प्राप्नुवन्ति, भवान् दूरे गच्छति, ते प्रबलाः भवन्ति, उपरि आगच्छन्ति। एतत् चलिष्यति निरन्तरम्। अर्थात् भवान् सर्वदा सर्वथा चक्रवर्ती राजा अथवा विश्वविजयी भवितुं न शक्नोति। अत्र गच्छति, जनाः पराजिताः शस्त्रबलेन, तर्हि अधः गच्छन्ति, किन्तु पृष्ठतः ये जनाः सन्ति ते उपरि आगच्छन्ति। एवं चक्रम् एतत् चलिष्यति। अतः अग्रे अग्रे वयं गच्छामः, ज्ञानम् अस्माकं पृष्ठे पृष्ठे स्वच्छ भारतस्य अभियानं चालयति, तर्हि कार्यं न चलिष्यति। सत्यं खलु? आम्। स्वच्छ भारत अभियानं मास्तु, किञ्चित् सङ्ग्रहणम् आवश्यकं। तर्हि प्रमाणपत्र पाठ्यक्रमे वयं पठितवन्तः, तस्य स्वच्छ भाषाभियानं सम्यक्, स्वच्छ भारत अभियानम् अथवा स्वच्छ मस्तिष्क अभियानं तु न कृतवन्तः सर्वे? न। परीक्षां लिखितवन्तः, प्रमाणपत्रं मास्तु, एवं वा? अस्तु, तर्हि स्मरन्ति सर्वम्। अस्तु, किं किं स्मरन्ति? अस्तु, पाठ्यपुस्तकानां नामानि कः कः स्मरति? प्रमाणपत्र पाठ्यक्रमे यानि पुस्तकानि सन्ति तेषां नामानि कः कः स्मरति? प्रथमं पुस्तकं किम्? एकं पुस्तकं नाम वदतु। संभाषणं, संभाषणं। सुन्दरं, स्मरन्ति सर्वे। अस्तु, वर्णमाला अस्ति, तत्र वयं किं किं पठितवन्तः? वर्णमालायां स्वर व्यञ्जनानि, स्वर, वर्णानां भेदान् पठितवन्तः। वर्णानां कति भेदाः सन्ति? द्वे। वर्णानां कति भेदाः सन्ति? प्रश्नम् अवगच्छतु। कति? पूर्णम् उत्तरम् आवश्यकम्। सन्ति। वर्णानां कति भेदाः सन्ति? दश। वर्णानां द्वे भेदाः सन्ति। भवती उत्तरं वदति वा? दश महोदय। दश महोदय तु एकः अस्ति। अत्र इति एव अस्ति महोदय। महोदयः एकः एव अस्ति, दश महोदय न। अस्तु, वराः व्यञ्जनानि, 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 व्यञ्जनानि। सुन्दरं। व्यञ्जनं दृश्यते? व्यञ्जनानि। व्यञ्जनानि, व्यञ्जन। सुन्दरम्। अस्तु,
वर्णानां द्वौ भेदौ स्तः। प्रश्नः बहुवचने किन्तु उत्तरं द्विवचने। भेदौ द्वौ। स्मरन्तु एतत् सर्वं प्रशिक्षणस्य प्रारम्भः अत्र भवति। वर्णानां कति भेदाः न जानामि, अतः प्रश्नः बहुवचने, किन्तु उत्तरं जानाति यत् द्वौ। वर्णानाम् एकः भेदः अस्ति, एतदपि उत्तरं सम्भवति यदि सत्यम् अस्ति तर्हि, किन्तु उत्तरं सत्यं नास्ति। व्याकरणदृष्ट्या शुद्धम् उत्तरं। वर्णानां द्वौ भेदौ स्तः। वर्णानां कति भेदाः सन्ति? ह्रस्व दीर्घः द्वौ भेदौ स्तः। वर्णानां द्वौ भेदौ स्तः। स्वरः व्यञ्जनं च कति भेदाः सन्ति? व्यञ्जन। वर्णानां द्वौ भेदौ स्तः। स्वरः व्यञ्जनं च। सुन्दरं। स्वराः कति सन्ति जानन्ति वा? त्रयोदश ह्रस्वस्वर सन्ति। प्रश्नं सम्यक् शृण्वन्तु। स्वराः कति सन्ति? स्वराः त्रयोदशं स्वराः त्रयोदशः सन्ति। त्रयोदश सन्ति। त्रयोदशः न, त्रयोदश सन्ति। सुन्दरं। स्वराः त्रयोदशः सन्ति। स्वराणां भेदाः कति सन्ति? ह्रस्वस्वर ह्रस्वस्वराः दीर्घस्वराः भेदः सन्ति। भेदौ स्तः। सुन्दरं। स्वराणां मुख्यरूपेण द्वौ भेदौ स्तः। यदि उत्तरमस्ति स्वराणां संख्या त्रयोदश, तर्हि भेदद्वयमस्ति। द्वौ भेदौ स्तः। कः कः भेदः? द्वौ इत्युक्ते कः कः भेदः? ह्रस्वस्वराः दीर्घस्वराः च भेदौ स्तः। ह्रस्वस्वराः दीर्घस्वर। सुन्दरं। यदि स्वराणां संख्या इतोपि अधिकी अस्ति 22, तर्हि स्वराणां त्रयः भेदाः सन्ति। ह्रस्वस्वराः, दीर्घस्वराः, प्लुतस्वराः। प्लुत इति एकम् इतोपि नाम अस्ति, किन्तु अस्माकं पाठ्यक्रमे अधुना प्लुतस्वराः न सन्ति, अतः द्वौ भेदौ स्तः इति उत्तरं। स्वराणां संख्या त्रयोदश। सुन्दरं। के स्वराः सन्ति त्रयोदश इति स्मरन्ति वा? ह्रस्वस्वराः के सन्ति? कति? ह्रस्वस्वराः अ, इ, उ, ऋ। ह्रस्वस्वराः है ना। आ, इ, उ, ऋ, ए, ई, औ। दीर्घस्वरः। सुन्दर। एतं विषयं किमर्थम् अहम् आरम्भं कृतवान्? एतस्य विषयस्य आरम्भं किमर्थं कृतवान्? यत् भवन्तः दक्षता पाठ्यक्रमे प्रवेशं कुर्वन्ति, किन्तु पृष्ठतनः पूर्वतनविषयः सम्पर्के भवतु, अस्माकं चिन्तने भवतु, सर्वदा स्मरणे भवतु। स्वराणां द्वौ भेदौ ह्रस्वः दीर्घः च। ह्रस्वस्वराः 5 सन्ति। अ, इ, उ, ऋ, लृ। उत्तमं। दीर्घस्वराः 8 सन्ति। आ, इ, उ, ऋ। एते 4। ए, ऐ, ओ, औ। एते 4। 4 मिलित्वा 8 दीर्घस्वराः, 5 ह्रस्वस्वराः, आहत्य 13 स्वराः सन्ति। सुन्दरम्। अग्रे व्यञ्जनानि कति सन्ति? 23 सन्ति। व्यञ्जनानि कति सन्ति? व्यञ्जनानि
व्यञ्जनानि व्यञ्जनानि त्रयस्त्रिंशत् सन्ति। व्यञ्जनानां कति भेदाः सन्ति स्मरन्ति वा? भेदाः सन्ति अथवा न? व्यञ्जनानां भेदाः भवन्ति न वा? स्पर्शव्यञ्जन व्यञ्जनानि त्रीणि भेदानि व्यञ्जना व्यञ्जनानि उष्मव्यञ्जनानि व्यञ्जनाः उष्मव्यञ्जनानि घोषव्यञ्जनः अघोषव्यञ्जनः तालव्यञ्जनः અને મહાપ્રાણ सोनल महोदय, अवनी महोदय, वयं वर्णमाला पुस्तके पठितवन्तः तावत् तत् बहु अधिकं तदस्ति। ते भेदाः सन्ति, घोष अघोष अल्पप्राण महाप्राण, एते भेदाः सन्ति एव, किन्तु एतत् वयं वर्णमाला पुस्तके न पठितवन्तः, अतः सर्वे छात्राः न जानन्ति। किन्तु यत् यत् वयं पठितवन्तः अत्र तावत् इदानीं चर्चां कुर्मः। तत् भवति तर्हि अन्य छात्राः सम्भ्रान्ताः भवन्ति, सम्भ्रान्तः कन्फ्यूजन। આમ આમ पुनः वदामि, સ્પર્શ વ્યંજનાः पुनः किं वदन्ति ते? कन्फ्यूजन ही कन्फ्यूजन है, सॉल्यूशन का पता नहीं। સ્પર્શ एवं मा भवतु। અને ઓલું કેવું છે ઉષ્ણ ઉષ્ણ વ્યંજન ઉષ્ણ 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 हाँ। વ્યંજન स्पर्शव्यञ्जनानि हम्म, अन्तःस्थव्यञ्जनानि उष्मव्यञ्जनानि ઉષ્મ વ્યંજન सुन्दरं सुन्दरं। व्यञ्जनानां त्रयः भेदाः सन्ति। भेद शब्दः पुल्लिङ्गे अस्ति खलु? एकः भेदः, द्वौ भेदौ, त्रयः भेदाः, त्रीणि भेदाः न। एकं पुस्तकम्, एकं पुस्तकं, द्वे पुस्तके, त्रीणि पुस्तकानि। पुस्तक शब्दः नपुंसकलिङ्ग, तर्हि त्रीणि नपुंसकलिङ्ग। एतदपि वयं वाक्यव्यवहारपुस्तके पठितवन्तः। अतः अग्रे यदा व्यवहारं कुर्मः तदा पूर्वपठितस्य विषयस्य प्रयोगः भवतु। अधुना पर्यन्तं वयं संस्कृतेन किञ्चित् किञ्चित् सम्भाषणं कृतवन्तः, प्रायः बहु अधिकं न कृतवन्तः, किन्तु अधुना वयं प्रयत्नं कुर्मः संस्कृतेन अपि सम्भाषणं कुर्मः। किंचित किंचित संस्कृतेन अपि संभाषणं कुर्मः। ये वर्ग जो है हमारा दक्षता पाठ्यक्रम में प्रवेश का वर्ग है, किंतु दक्षता में प्रवेश के लिए आपको हम यदि किसी भारत से किसी दूसरे देश में, दूसरे कंट्री में यदि जाते हैं तो वहां जाने के लिए हमें कुछ आवश्यकता पड़ती है ना। अपना देश छोड़ के दूसरे देश में जाते क्या आवश्यकता पड़ती है? पासपोर्ट। पासपोर्ट की। पासपोर्ट वस्तु वीजा और पासपोर्ट क्या? हाँ, वीजा और पासपोर्ट वस्तुतः होता क्या है? वीजा और पासपोर्ट क्या होता है? परमिशन लेना, परमिशन होती है। परमिशन किस चीज की परमिशन होती है? वहाँ रहने के लिए, देश में जाने के लिए जाना हो तब। हाँ, वीजा ठीक। है, एक चीज है उस देश में जाने के लिए, दूसरी क्या परमिशन होती है? एंट्री के लिए, एंट्री के लिए, लेकिन दूसरे देश में एंटर होने के लिए। ठीक है, लेकिन उससे भी ज्यादा कुछ चीज महत्वपूर्ण होती है। वो तो वहाँ का क्या हो सकता? सिटीजनशिप होता है ना, सत्यम। सिटीजनशिप होता है। रहने का। हाँ, भारत का जो है, भारत देश के जो विदेश विभाग, वो ये बताते हैं कि अमुक व्यक्ति भारत देश का, हमारे भारत गणतंत्र राज्य का, ये देश भारत गणतंत्र का नागरिक है और ये उस देश में निवास के योग्य है। पर योग्य तब होता है जब वो उस देश का स्थायी निवासी हो। लेकिन कोई व्यक्ति, किसी भी व्यक्ति के पास किसी भी देश की नागरिकता नहीं है, कल्पनां कुर्वन्तु, कस्य अपि देशस्य नागरिकता नास्ति, तर्हि तस्य पासपोर्ट विदेश गमन पत्र निर्माणं संभवति वा? न संभवति। हाँ, प्रथमं नागरिकता प्रमाणपत्रम् आवश्यकम्, अनन्तरं विदेश यात्रा निमित्तं पासपोर्ट निर्माणं भवति, अनन्तरं तस्य वीजा निर्माणं भवति, गमनागमनार्थम् आवश्यक सर्वमपि कार्यं भवति। यदि वो पहले देश में ही स्थायी नहीं है, यदि आप लोग प्रमाण पत्र में ही स्थायी नहीं है, तो दक्षता में प्रवेश की आपको अनुमति मिल सकती है क्या? नहीं। इंजल महोदय,
नहीं। तो इसी के लिए ये पुनरावर्तन वर्ग है। पीछे के वर्ग से आपको कनेक्ट किया जा रहा है कि हम पीछे क्या क्या पढ़ के आए हैं। तो वर्णमाला का ये पुनरावर्तन चल रहा है। वर्णमाला, वाक्य व्यवहार और जो भी हमने प्रमाण पत्र में पढ़ा है, थोड़ा सा उसका पुनरावर्तन कर रहे हैं ताकि आपने क्या क्या पढ़ा है आपको याद हो सके और आगे कहाँ जाना है वो रास्ता आपको मिल सके। तो वर्णमाला में हमने देखा वर्णों के दो भेद है, स्वर और व्यंजन। स्वर के फिर दो भेद हैं, हल और क्षम्यताम, स्वर, वर्णों के दो भेद है स्वर और व्यंजन। स्वरों के दो भेद है ह्रस्व और दीर्घ। ह्रस्व वर्ण कितने हैं? 5 और दीर्घ वर्ण 8। अस्तु, व्यंजन वर्णाः त्रयस्त्रिंशत् सन्ति, सत्यं खलु? तर्हि व्यंजन वर्णानां कति भेदाः सन्ति? त्रयः भेदाः। व्यंजन, हाँ, उत्तरं यदा ददाति तर्हि पूर्णम् उत्तरं दातव्यम्। एकं संकल्पं कुर्वन्तु, अहं पूर्णम् उत्तरं वदिष्यामि, अर्धम उत्तरम न। आधा उत्तर है वो हमारी असावधानी का प्रतीक होता है। अभी हम सीखने के लिए बैठे, प्रारंभिक स्तर पे है, इसलिए उत्तर पूरा देना है। जब आप सीख जाते हैं फिर हमें समय की रक्षा करनी होती है, कम समय में ज्यादा, उस समय शॉर्ट उत्तर, शॉर्ट आंसर दे सकते हैं। अभी सीखने के लिए कंजूसी नहीं करनी है। हाँ, व्यंजनानां त्रयः भेदाः सन्ति। व्यंजनानां त्रयः भेदाः के सन्ति? उन्नति महोदय। आं महोदय, व्यंजनानि त्रयभेदाः स्पर्शव्यंजनानि, अन्तःस्थव्यंजनानि, उष्मव्यंजनानि च सन्ति। सुंदर। व्यंजनानां त्रयः भेदाः सन्ति। एकं स्पर्शव्यंजनानि, द्वितीयं अन्तःस्थ व्यंजनानि, तृतीयः भेदः ऊष्म व्यंजनानि। अन्तःस्थ ऊष्म इति चत्वारः वर्णाः सन्ति। स्पर्श व्यंजनानि कानि सन्ति? आकृतिः स्मरति वा? कः वदति स्पर्श व्यंजनानि कानि कानि सन्ति? अहं वदामि। अवनी महोदया वदतु। अवनी महोदया वदतु। स्पर्शव्यञ्जनानि 20 सन्ति। क, ख, ग, घ, अं, च, छ, ज, ज, यं, ट, ठ, ड, ढ, ण, त, थ, द, न, सॉरी, प, फ, ब, भ, म। सुंदर, बहुत सुंदर। कति सन्ति? आहत्य कुल कितने सन्ति? 20। कस्मिन् विद्यालये पठितवती? भवती एवं 25 रूप्यकाणि दत्वा यदि वदति 20 रूप्यकाणि सन्ति तर्हि स धनिकः भवति। आपणिकः धनिकः भवति। 25 स्पर्श व्यंजनानि सन्ति। क, ख, ग, घ, ङ, च, छ, ज, झ, ञ, ट, ठ, ड, ढ, ण, त, थ, द, ध, न, प, फ, ब, भ, म। क इत्यतः आरम्भं कृत्वा म पर्यन्तं। क तः आरभ्य, क तः आरभ्य म पर्यन्तं 25 स्पर्श व्यंजनानि। क, ख, ग, घ, ङ कंठतः उच्चारणं भवति, अथ कंठ्यवर्णाः। च, छ, ज, झ, ञ तालुतः उच्चारणं भवति, तालुभाग, अतः तालव्य वर्णाः। यदि स्मरणम् अस्ति सुंदरम उत्तमम, नास्ति स्मरणम् अति उत्तमम, पुनः स्मरिष्यामः, चिंता मास्तु। अग्रे सन्ति ट, ठ, ड, ढ, ण। ट, ठ, ड, ढ, ण मूर्धा भागे मूर्धन्य वर्णाः। त, थ, द, ध, न दन्त्य वर्णाः। दन्ते स्पर्शः भवति, मूर्धनि स्पर्शः भवति, तालु स्थाने स्पर्शः भवति, अतः तालव्य वर्णाः। मूर्धा स्थाने स्पर्शः भवति, मूर्धन्य वर्णाः। दन्ते स्पर्शः भवति,
दन्त्यवर्णः प ओष्ठ द्वयोः ओष्ठयोः स्पर्शः भवति प फ ब भ म अतः ओष्ठ्य वर्णः। इन वर्णों में उच्चारण जब करते हैं इन वर्णों का तो इन वर्णों में स्पर्श की प्रधानता होती, स्पर्श मुख्य होता है, इसलिए स्पर्श व्यंजनानि। अस्तु सुंदरम। अंतःस्थ व्यंजनानि कानि कः वदति? सुषमा महोदया वदति वा? आम् आचार्य एकनिमिषम्। ऊष्म व्यंजनानि कानि कः वदति? अहं आचार्य वदामि। अहं वदामि अन्तःस्थव्यञ्जनानि। हाँ, सुषमा महोदया वदतु अंतःस्थ व्यंजनानि। व्यञ्जनानि य र ल व इति। सुंदर। अपर्णा महोदया भवती वदति वा ऊष्म व्यंजनानि कानि? अक्षय महोदय वदति वा? हाँ, अपर्णा महोदया वदतु। स्वागतम् स्वागतम्। श श श श स ह क्ष। सुंदर सुंदर। श श स ह ह। उत्तम। अस्तु, वर्णमाला पुस्तके वर्णानां परिचयं प्राप्तवन्तः। इतोपि अग्रे किं किं पठितवन्तः स्मरन्ति वा? कोऽपि साररूपेण वक्तुं शक्नोति वा? वर्णमाला पुस्तके सारांशरूपेण वयं किं किं पठितवन्तः वक्तुं शक्नोति कोऽपि? कोऽपि न वदति? हाँ, कृपया करोतु। अभी जो बताया है वही बताना है ना आचार्य? नहीं, इसके अतिरिक्त ये तो बता दिया, इसका पुनरावर्तन नहीं करना है। आम् वदामि सर। इसके अतिरिक्त। इसके अतिरिक्त हाँ, अक्षय महोदय उक्तवान् वा? अहं वदामि महोदय। हाँ, संयुक्त वर्णः प्रज्योत महोदय उक्तवान्। हाँ, रेखा महोदय, रेखा एक कोटे। स्वरेण सह व्यञ्जनानि। स्वरेण व्यञ्जनानि। सुन्दरम्। इतोपि? स्वराः मात्राः च। स्वराः मात्राः च। सुन्दरम्। इतोपि किं किं पठितवन्तः? सदृशवर्णान् अपि पठितवन्तः। हाँ, क्षम्यतां, घ तथा ध सदृशवर्णः, च तथा ज, प तथा षट्कोण इति श समानवर्णाः सन्ति। लेखने दोषः मा भवतु, अतः सदृशवर्णानाम् अपि वयम् अध्ययनं कृतवन्तः। सुन्दरम्। इतोपि? मात्रायाः अभ्यासः। हाँ, मात्रा अ अस्ति तर्हि आकारस्य मात्रा ए ऐ ओ औ इति मात्राणां 12 इति वयं वदामः, मात्रायाः अभ्यासं कृतवन्तः। सुन्दरम्। इतोपि वयं किं पठितवन्तः? संख्याभ्यासः। संख्याभ्यासः। सुन्दरम्। इतोपि? पदसूची। पदसूचितः किं शिक्षितवन्तः, किं पठितवन्तः? प्रज्योत महोदय उक्तवान् संयुक्तवर्णाः इति। संयुक्तवर्णाः इति पठितवन्तः। इतोपि एकः मुख्य विषयः अस्ति, परीक्षायाम् आगतः आसीत्। किं पठितवन्तः? सूक्तिं महोदय। सूक्तिः अपि अस्ति। सुन्दरम्। इतोपि इतोपि किञ्चित् आवश्यकम्। वाक्यलेखनाभ्यासः। वाक्यलेखनाभ्यासः। जयश्री महोदया उक्तवती। जयश्री दवे किं वदति? किम् उक्तवती? वाक्यलेखनाभ्यासः। सुन्दरम्। बाला महोदया किम् उक्तवती? वाक्यविश्लेषण। हाँ, वाक्यविश्लेषणम् अथवा शब्दविश्लेषणम्? शब्दविश्लेषणम्। हाँ, वस्तुतः वर्णविश्लेषणम् अस्ति। शब्दः अस्ति राजेशः। अत्र कः कः वर्णः? र अधिकम् आ अधिकम् आ ज अधिकम् अ ज अधिकम् ए अधिकम् अधिकम् शङ्करवर्णः अधिकम् अ सुन्दरम्। वर्ण विश्लेषणं वर्णानां पृथक्करणं
वर्णानां भेदः पृथक, वर्ण विश्लेषणमपि वर्ण संश्लेषणमपि, ये सब पढ़ा था ना? आम् स्मरन्ति अधुना? परीक्षायामपि आगतवन्तः। सत्यम। तो सारांश में इतनी चीजें हमने पढ़ी और आपके पास में सर्वेषां समीपे पीडीएफ तो अस्ति एव। आप सबकी प्रमाण पत्र की पुस्तकें जिनको नहीं मिली है उनकी मेरे पास सुरक्षित है। जब आगे हमारा मिलना होगा अहम भवताम पुस्तकानि समर्पयामि। आपकी जो पुस्तकें है देर से पहुंची थी पिछले सत्र में, तो प्रमाण पत्र के इस वर्ष के छात्रों को मैं दे रहा हूं आपकी पुस्तकें, और उनकी जैसे ही आएगी मैं आपको उपलब्ध करवा दूंगा। तो थोड़ी सी व्यवस्था की दृष्टि से की है। और पिछले वर्ष की दक्षता की पुस्तकें जो उपलब्ध हैं, उन छात्रों को नहीं दे पाए थे, उनकी पुस्तकें अभी मैंने आपको पहुंचाई है। और आपकी जब पुस्तकें दक्षता की आएगी तो पिछले वर्ष के छात्रों को हम दे देंगे, क्योंकि उन्होंने परीक्षा पास की है तो उनको पुस्तकों से समस्या नहीं है। तो थोड़ा सा ये व्यवस्था की थी इस तरह से, पर याद रखिएगा आपकी प्रमाण पत्र पुस्तकें मेरे पास है और मैं आपको उपलब्ध करवा दूंगा। पर तब तक के लिए पीडीएफ भवताम समीपे अस्ति, और पीडीएफ में से एक बार बैठ करके वर्णमाला की विषयानुक्रमणी, उस पुस्तक में क्या क्या है, एक ही पेज की विषयानुक्रमणी है, तो क्या क्या हमने पढ़ा, कौन से पेज पर क्या वस्तु है, उसको एक बार बोल करके पढ़ लीजिएगा। कह कह पठिष्यति, कौन कौन पढ़ेंगे? अहम वदामि वा सर। अहम पठामि। हाँ अस्तु, तो कह कह पठिष्यति अभी नहीं पढ़ना है। कौन कौन पढ़ेगा? अहम पठिष्यामि। अहम पठिष्यामि। अहम पठिष्यामि। हाँ सभी पढ़िएगा। तो पूरे वर्ष में पूरी पुस्तक में आपने क्या पढ़ा वो एक पेज में आपको सामने मिल जाएगा। सारांश पूरी पुस्तक का, विषयानुक्रमणी जो है सारांश होता है, और पूरा विषय आपकी आंखों के सामने आ जाएगा। नए विषय में प्रवेश से पहले आपको ये जानकारी सामने होनी चाहिए। अस्तु उत्तमं। द्वितीयम् अस्ति वाक्य व्यवहारः पुस्तकं किन्तु त्यजामि। तृतीयं पुस्तकम् अस्ति वाक्य विस्तरः। वाक्य विस्तर पुस्तके वयं किं किं पठितवन्तः, स्मरन्ति वा? पाठाः पठितवन्तः। पाठान् पठितवन्तः। सुन्दरं। कति पाठान् पठितवन्तः? पंचविंशतिः पाठान्। पंचविंशतिः पाठान् पठितवन्तः। सुन्दरं, बहु उत्तमं। प्रथमः पाठः कः? वाक्यविस्तरपुस्तके प्रथमः पाठः कः? किं नाम? एकम् एकं पृच्छामि, तेन सार्थकता भवति। अहं क्रमशः नाम वदामि, अथवा अक्षय महोदय भवान् नाम वदतु। अर्चना महोदय, प्रथमः पाठः कः? भवती नाम वदति वा? प्रथमः पाठः मम गृहम् अस्ति। मम गृहम् अस्ति। द्वितीयं रेखा एकबोटे महोदय, द्वितीयः पाठः कः? द्वितीयपाठः उत्तमछात्रः अस्ति। सुन्दरम्। अस्तु अर्चना महोदय, प्रथमः पाठः अस्ति, पाठ्यबिन्दुः कः अस्ति, स्मरति वा? प्रथमपाठे वयं किं पठितवन्तः? एषः, एषा, एतत्। सुन्दरम्। एषः, एषा, एतत्। इतोपि किं किं पठितवन्तः? और क्या पढ़ा था? मिस नहीं, और क्या क्या मतलब सर? समझ में नहीं आया मुझे। थोड़ा विस्तार से यदि बताना चाहे तो, और इसी को थोड़ा स्पष्ट करके बताना चाहे। एषः, एषा, एतत् ये शॉर्ट में बताया आपने, लेकिन इसका थोड़ा विस्तार नहीं हो सकता है, क्या पढ़ा था? मम नाम, अहम। हाँ, और उत्तम प्रयत्न। अन्यः कः प्रयत्नं करति? और कौन बता सकता है कि प्रथमः पाठः मम गृहम्, अत्र वयं किं किं पठितवन्तः? यहाँ पे हमने क्या पढ़ा था? शिल्पा महोदय वदतु। अत्र वयं मम परिचयः पठितवन्तः। परिचय किं किं? हाँ, परिचयः
मम नाम एतत् पाठ अत्र वयं उद्यानं महानसः च वर्णनं पठितवन्तः। सुन्दरं। महानसस्य वर्णनम् उद्यानस्य वर्णनं च पठितवन्तः। सुन्दरम्। अत्र सर्वनाम शब्दानां प्रयोगः अस्ति। कः कः सर्वनाम शब्दः अस्ति? वैशाली महोदया वदति वा? वैशाली नावघरे। अहं प्रयत्नं करोमि। एषः, एषा, एतत्, सा, ते, ताः। सर मुझे इतना ही याद है, मैंने कुछ पढ़ा ही नहीं है। मैंने अभी अच्छा। शुरू की है एक्चुअली आज से ही, क्योंकि यही टाइमिंग मुझे सूट होता है। अच्छा। और दिन भर मुझे ऑफिस की वजह से मैं नहीं कर पाती हूँ। अस्तु, तो चिंता अभी नास्ति। मैं पढ़ाई करूंगी ठीक से, पर प्रयत्न करूंगी अस्तु, भी। सम्यक्। अश्विनी महोदया भवती वदति वा? आम्। कृपया। एषः, एषा, एतत्, एते, एतानि, एताः। क्रमशः वक्तुं शक्नोति वा? सम्यक् वदति। आम्। मम, एतत्, एषः, एषा, एते, एतौ, एताः, एतानि। उत्तमः प्रयत्नः अस्ति, किन्तु इतोपि किञ्चित् क्रमशः कः प्रयत्नं करोति इतोपि? अहं वदामि। दीपावली महोदय। पुल्लिङ्गे सर्वनाम एषः, एतौ, एते। स्त्रीलिङ्गे एषा, एते, एताः। नपुंसकलिङ्गे एतत्, एते, एतानि। सुन्दरं, पर्याप्तं, बहु उत्तमं। मम प्रश्नस्य अपेक्षा आसीत् एतादृशम् उत्तरं। भवन्तः सर्वे प्रयत्नं कृतवन्तः, उत्तमः प्रयत्नः। आप सबके उत्तर बहुत अच्छे हैं, अच्छे से प्रयत्न किया, अभ्यास किया। पर मुझे जो प्रयत्न पूछना था या मैं जो उत्तर चाह रहा था वो ये उत्तर था। उत्तम, आपने अपनी तरफ से किया प्रयत्न, उस क्रम से बताया। यहाँ पर जो मेरी अपेक्षा थी वो इस तरह। एक सर्वनाम शब्द है एतद, और उसके पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग, एकवचनम, द्विवचनम, बहुवचनम, एकवचनम, द्विवचनम, बहुवचनम, एकवचनम, द्विवचनम, बहुवचनम। द्वितीय सर्वनाम शब्द कः अस्ति? दूसरा सर्वनाम शब्द कौन सा था? एक तो एतत्, किम शब्द। किम शब्द। हाँ, किम शब्द से रूपाणी यशोदा महोदया वदति वा? एकवचनः कः, का, किम। द्विवचनः कौ, के। बहुवचनानि के, काः, कानि। सुंदर। एकवचनम, द्विवचनम, बहुवचनम, किंतु पुल्लिंगम, स्त्रीलिंगम, नपुंसकलिंगम एवं वक्तुं शक्नोति वा? आम्। कृपया। पुल्लिंगम कः, कौ, के। स्त्रीलिंगे का, के, काः। नपुंसकलिंगे किम, के, कानि। सुंदरम, बहु उत्तमम्। तृतीयः अपि सर्वनाम शब्दः आसीत् प्रथम पाठे। कः सः सर्वनाम शब्दः जानाति वा कोऽपि? एषः, मम। एषः इति अभवत्, कः इति अभवत्? एषः अभवत्, कः इति अभवत्? मम, अस्मत् शब्दस्य मम नाम, मम। मम इति न, मम न। शब्दस्य महोदय वदति वा? अस्मत्। रमेश महोदयः वदति वा? सत्यं, तद् शब्दः। तद् शब्दः पुल्लिंगे, स्त्रीलिंगे, नपुंसकलिंगे रूपाणि वदति वा रमेश महोदय? सीताबेन भवती वदति वा? सः, तौ, रमेश महोदय वदतु। अस्तु, वदतु। सम्यक्। सः, तौ, ते। सत्यं।
सा ते ताः तत् ते तानि। सुंदर, बहु उत्तम। तो 3 सर्वनाम शब्द थे जो हमने 5 पाठ में पढ़े थे, अथवा 3 पाठ में पढ़े थे वाक्य व्यवहार पुस्तक में। वो यहाँ पर एक ही पाठ में हमने पढ़ा। वाक्य व्यवहार पुस्तके प्रथमः पाठः, द्वितीयः पाठः, तृतीयः पाठः। अत्र पर्यन्तं वयं पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग, एकवचनं, द्विवचनं, बहुवचनं त्रयाणां सर्वनाम शब्दानां विषये पठितवन्तः। एतद् सर्वनाम, तद सर्वनाम, किम सर्वनाम, उनको हमने वाक्य व्यवहार पुस्तक से 3 पाठ में पढ़ा था। वाक्य विस्तर पुस्तके वयम एकस्मिन् प्रथम पाठे पठितवन्तः। तो पहले पाठ का सारांश क्या है? एषः, एषा, एतत्। किंतु थोड़ा सा विस्तार करना है तो एतद सर्वनाम, तद सर्वनाम और किम सर्वनाम, पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग, एकवचन, द्विवचन और बहुवचन। इतना यदि आपने बोल दिया तो पहले पाठ का सारांश आ गया। फिर आप महानस का वर्णन कीजिए, चाहे उद्यानम का कीजिए, चाहे किसी दुकान आपनः का वर्णन कीजिए, चाहे विद्यालय का वर्णन कीजिए, किसी का भी कीजिए। इन सर्वनाम का प्रयोग करके आप कुछ भी वर्णन कर सकते हैं। स्पष्टम खलु? अस्तु, उत्तमम। द्वितीय पाठ, अभी मैं सब पाठ का पाठ्य बिंदु केवल पूछ लूंगा, विस्तार से चर्चा नहीं करेंगे। ये एक आपके सामने थोड़ा सा चर्चा खोलने के लिए की कि आपको चिंतन कहाँ तक करना है दक्षता में प्रवेश से पहले, पीछे का स्मरण करने के लिए ये सब चीजें। अभी जैसे ही आपने महानसः सुना होगा, वो पूरा पाठ आपकी आंखों के सामने होगा। मम गृहम पाठस्य नाम, प्रथमः पाठः पाठस्य नाम मम गृहम, मम नाम गोविंदः, एतद् मम गृहम्, एषः मम तातः, एषा अम्बा, एषः महानसः, एतौ घटौ, एते चषकाः, एषा स्थालिका, एते अग्निपेटिके, एते अग्निपेटिके, एताः छुरिकाः। पूरा चित्र केवल पाठ का नाम लेने से ही एक बार बोल करके यदि आपने पढ़ा हो तो एतत् उद्यानम, एते मल्लिकालते, एतानि पुष्पाणि, अथवा एते फले, एतानि पुष्पाणि, एषा लता, एते मल्लिकालते, एताः कुल्याः। पूरा पाठ आपके सामने आएगा प्रश्नोत्तर, किंतु इतनी विस्तार से अभी चर्चा नहीं करें। आप विषयानुक्रमणि पढ़िए। पाठस्य नाम मम गृहम, पाठ्य बिंदु एषः, एतौ, एते, अथवा एषः सः किम, अथवा एषः, एषा, एतत्। इतना याद रखें तो उसके साथ जुड़े हुए सभी शब्द आपको ध्यान आ जाएंगे, और उतना ध्यान आया तो पर्याप्तम अस्ति। स्पष्टम? हाँ। द्वितीय पाठ, पाठस्य नाम कः वदति? द्वितीय पाठ, पाठस्य नाम तथा पाठ्य बिंदु शीघ्रं शीघ्रं वदतु। सभी अपना एक एक पाठ, एकमेकं पाठं स्मरन्तु। प्रथमः छात्रः, वर्तमानकाले प्रथम पुरुषः, तितः अन्ति, सन्ति, पठतः पठन्ति। सुंदर। वर्तमान काले प्रथम पुरुषः, तितः अन्ति, अस्तिस्तः सन्ति, अथवा पठति पठतः पठन्ति। अत्र द्वितीयः पाठ वाक्य व्यवहार पुस्तके पंचमः पाठ अस्ति, क्रियापदानि, क्रियापद परिचयः, क्रियापद प्रयोगः। सत्यं खलु? और अस्तिस्तः सन्ति, किम, आम, न इति वाक्य व्यवहार पुस्तके चतुर्थः पाठ। किम, किम एषः दर्पणः, आम एषः दर्पणः। किम एषः चलभाषः, आम एषः चलभाषः। किम एतत् पुस्तकं, न एतत् पुस्तकं न। किम एतत्
संगणकम अस्ति न एतत् संगणकम नास्ति एषः चलभाषः अस्ति नास्ति अस्तिस्तः सन्ति इति वयं चतुर्थे पाठे पठितवन्तः। स्मरन्ति खलु किञ्चित् किञ्चित्? आम् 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 किञ्चित् किञ्चित् स्मरन्ति, सम्यक्। पंचमे पाठे वर्तमानकालस्य प्रथमपुरुषः क्रियापदानां प्रयोगः। सुन्दरम्। अत्र वाक्यविस्तरपुस्तके तृतीयः पाठः कः? तृतीयपाठस्य नाम किं? कः वदति? अहं वदामि। दीपावली पुस्तकः तृतीयः पाठः वयं मिलामः। पाठ्यबिन्दुः अहम् आवां वयं त्वं युवां यूयम्। सुन्दरम्। अहम् आवां वयं त्वं युवां यूयम् इति पाठं वाक्यव्यवहार पुस्तके वयं षष्ठे पाठे पठितवन्तः। छठे पाठ में पढ़ा था। अत्र तृतीयः पाठः वयं मिलामः। सुन्दरम्। चतुर्थः पाठः कः? चतुर्थ पाठस्य नाम सीताबेन। चतुर्थः पाठः सज्जनौ राम सोमौ। सुन्दर। पाठस्य बिन्दु एतौ तौ। प्रथम पाठे वयं पठितवन्तः, तत्रैव द्विवचनस्य पुनः अभ्यासः। सुन्दर। पंचमः पाठः कः? वर्षाकालः। सुन्दर वदति। हाँ, पाठ्यबिन्दुः किं प्राप्तिः? बहुवचनं। बहुवचनं। पठन्ति, लिखन्ति, वदन्ति। पाठस्य नाम अस्ति वर्षाकालः। वर्षाकाले गगने मेघाः भवन्ति, ते गर्जन्ति, सौदामिन्यः स्फुरन्ति, कृषकाः कृषिं कुर्वन्ति, सस्यानि वर्धयन्ति। अन्ति इति प्रयोगः बहुवचनस्य प्रयोगः। क्रियापदानां प्रयोगः अस्ति, तत्र बहुवचने प्रयोगः। क्रियापदानां बहुवचनं भवति तर्हि शब्दस्य अथवा सर्वनाम शब्द अस्ति तस्य अपि बहुवचनं भवति। सत्यं खलु? आम्। हाँ, एतत् वयं पंचमे पाठे पठितवन्तः। वर्षाकालः इति नाम आगच्छति पाठस्य, तेन सह तस्य सम्बद्धानि वाक्यानि अपि स्मरणे आगच्छन्ति। वर्षाकाले किं किं भवति? गगने मेघाः भवन्ति, मयूराः किं कुर्वन्ति, सौदामिन्यः किं कुर्वन्ति, कृषकाः किं कुर्वन्ति, क्षेत्राणि कथं भवन्ति, जलेन पूर्णानि, कूपाः नद्यः परिपूर्णाः, तत्सर्वं वर्णनं मनसि आगच्छति। सुन्दरम्। षष्ठः पाठः कः अस्ति? कः स्मरति? षष्ठः पाठः मथुरा यात्रा। ओ सुन्दरम्। पाठ्यबिन्दु? पाठ्यबिन्दुः भवान् भवन्तौ भवन्तः भवती भवत्यौ भवत्यः इति। वाक्यव्यवहार पुस्तके वयं षष्ठे पाठे मुख्य रूपेण अहम् आवां वयं त्वं युवां यूयं तथा भवान् भवन्तौ भवन्तः भवती भवत्यौ भवत्यः इति पठितवन्तः एकस्मिन् पाठे। अत्र पंचमे पाठे षष्ठे पाठे अस्ति भवान् भवन्तौ भवन्तः, तृतीय पाठे वयं मिलामः इत्यत्र उत्तमपुरुष तथा मध्यमपुरुष अहम् आवां वयं त्वं युवां यूयं। तत्रापि षट्सु पाठेषु वाक्यव्यवहारे अपि षट् पाठेषु वयम् एतान् विषयान् पठितवन्तः। अत्र अपि षट्सु पाठेषु क्रमभेदेन, क्रमस्य भेदः अस्ति, क्रमभङ्गः अस्ति, किन्तु एतान् एव विषयान् पठितवन्तः। अत्र पर्यन्तं सर्वं स्पष्टं खलु भवतां सर्वेषाम्? आम्। हाँ आचार्य, लेकिन आपने ये अभी जो बताया है ना, इसका जो लिंक लगाई है तृतीय पाठ से षष्ठ पाठ के लिए, वो लिंक अभी समझ में आती है। पहले कुछ गड़बड़ हो गई थी सब। हाँ ठीक है, तो इसीलिए मैंने विषय लिया। और उस समय प्रमाण पत्र में आपको ये करवाता तो उस समय आपको थोड़ा ऊपर से जाता, लेकिन ये चीज समझ में भी आनी चाहिए थी। तो अभी आप बॉर्डर पे खड़े हैं प्रमाण पत्र और दक्षता की, तो उस समय तो आपको कम से कम स्पष्ट होना चाहिए कि आपने क्या क्या पीछे पढ़ा है।
तो आगे आपको आगे के विषय को भी इस तरह से आप लिंक कर पाएंगे, समझ पाएंगे। उसका पाठ्यक्रम अलग है, पाठ्य पुस्तकें अलग है, किंतु फिर भी एक विषय को हम 2-3 तरह से घुमा के अलग अलग तरह से पढ़ते हैं, तो उसको समझने की क्षमता हमारी बढ़ती है। उस विषय में चिंतन का स्तर, चिंतनस्य स्तरः वर्धते, वृद्धः भवति। सुंदरम। अधुना बहुविस्तरं न करोमि। सप्तमः पाठः, सप्तमस्य पाठस्य नाम कः वदति? अधुना पर्यन्तं न उक्तवान् तादृशः कोऽपि एकः वदतु। जिन्होंने अब तक नहीं बोला उनमें से कोई बोल सकते हैं। सप्तमः पाठः प्रश्नोत्तराणि। श्वेता महोदय, प्रश्नोत्तराणि। प्रश्नोत्तराणि अत्र किं किं पठितवन्तः वयं? प्रश्नवाचकशब्दाः। कति शब्दाः सन्ति? के सन्ति? सप्तककाराः। सुंदरम। संक्षेपेण वदति तर्हि प्रश्नवाचक मुख्य रूपेण 7 शब्दाः, एवं अधिकाः सन्ति किन्तु मुख्य रूपेण 7 सन्ति। किं के कानि? एकं किं। द्वितीयः शब्दः कः? कुत्र, कुत्र, कदा, कति, कति, किमर्थं, किमर्थं, कुतः, कुतः, न स्मरामि। कदा, भवत्याः स्वास्थ्यं, कदा, कथं, ओहो, कथं न स्मरामि, कुत्र गच्छति? किम् अस्ति अत्र? अस्तु, एकवारं स्मरन्तु। मुख्यरूपेण 7 शब्दाः सन्ति। किं, कति, कुत्र, कथं, किमर्थं, कदा, कुतः। एक विशिष्ट क्रमेण यदि वयं पठामः, विभक्ति क्रमेण वदामि। किम, किम शब्दः अस्ति। किम इत्युक्ते केवलं किं न, किम इत्युक्ते अभी हमने पहले पाठ में पढ़ा था, पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। कः, कौ, के, का, के, काः, किम, के, कानि। एकवचनं, द्विवचनं, बहुवचनं, पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग, सर्वमपि किम शब्दे, किम शब्दे अस्ति। सत्यं खलु? किम इति सारांश शब्द अस्ति, किन्तु तत्र विस्तार अस्ति। 9 शब्दाः सन्ति न्यूनतमं, कम से कम 9 शब्द, और उनकी ये प्रथमा विभक्ति थी तीनों की। 7 विभक्तयः सन्ति, तत्सर्वमपि किम शब्दे अस्ति। किम का मतलब केवल ये नहीं है केषु, कस्मिन्, कस्मात्, कुतः, सर्वं किम शब्दे एव अस्ति, किन्तु तत् केवलं वयं प्रतीक रूपेण स्वीकुर्मः। यतोहि अन्यासां विभक्तीनां प्रतीक रूपाणि अत्र सन्ति। तो किम इति शब्देन यदि प्रश्नः भवति तर्हि उत्तरं प्रथमा विभक्ति मध्ये भवति अथवा द्वितीया विभक्ति मध्ये भवति। किम शब्द से यदि प्रश्न होता है, भवतः नाम किम, मम नाम राजेशः, का विभक्ति ही? प्रथमा विभक्ति। भवान किम खादति, भवान किम लिखति, भवान किम पठति। उत्तरं कस्यां विभक्त्याम् आगच्छति? द्वितीया विभक्ति। अहम लेखम लिखामि, लेखम द्वितीया। अहम पाठम पठामि, अहम रोटिकां खादामि, अहम सूपं खादामि, अहम भोजनं खादामि, द्वितीया विभक्ति। तर्हि किम शब्द द्वारा यदि प्रश्नः भवति तर्हि प्रथमा विभक्ति ही भवति अथवा द्वितीया विभक्ति। सत्यं खलु? स्मरणे भवति? अपरः शब्द अस्ति कति। कति शब्द द्वारा यदि प्रयोगः भवति तदापि प्रथमा तथा द्वितीया विभक्त्याः प्रयोगः भवति। विशेष रूपेण प्रथमा। अत्र कति छात्राः सन्ति, अत्र कति बालकाः सन्ति, अत्र कति बालिकाः सन्ति, अत्र कति पुस्तकानि सन्ति। प्रथमा विभक्ति। अहम कति पुस्तकानि ददामि, का विभक्ति ही? प्रथमा बहुवचन। कति पुस्तकानि ददामि, चतुर्थी, ददाति चतुर्थी। अस्तु, अत्र आगच्छ। अहम कति बालकान् प्रश्नं पृच्छामि, अहम कति बालकान् पृच्छामि। तृतीया इति कः वदति, कः पाठितवान्?
द्वितीय बालकान् द्वितीया विभक्ति बहुवचनमस्ति। अहं न पाठितवान् तृतीया विभक्ति, मम नाम मा स्वीकरोतु। द्वितीया विभक्ति कति बालकान्, कति बालिकाः, कति पुस्तकानि। तर्हि किं शब्द तथा कति शब्दस्य प्रयोग प्रथमा विभक्ति मध्ये अपि भवति, द्वितीया विभक्ति मध्ये अपि भवति। स्पष्टम्? अस्तु, अग्रे चलामः। तृतीया विभक्तिः भवति, तर्हि कथम् इति प्रश्नः भवति। अहं लोकयानेन गच्छामि। प्रश्नः, अहं कथं गच्छामि? लोकयानेन तृतीया विभक्ति। कथम् इति प्रश्नः। अहं कथं लिखामि? अहं लेखन्या लिखामि। अहं काव्यं लिखामि। कथं लिखामि? लेखन्या लिखामि। अहं केशसज्जां करोमि। अहं केशसज्जां करोमि। प्रश्नः किं भविष्यति? कथं केशसज्जां करोति। उत्तरं किं भविष्यति? कङ्कतेन। स्पष्टं खलु? कथं कङ्कतेन, तृतीया विभक्तिः। स्पष्टं? हस्तेन लिखामि। हस्तेन लिखामि, यानेन गच्छामि, मुखेन खादामि, हस्तेन खादामि, कङ्कतेन केशसज्जां करोमि, उपनेत्रेण पश्यामि। कथं? पुनः भवतः स्वास्थ्यं कथम् अस्ति? मम स्वास्थ्यं सम्यक् अस्ति इत्यपि उत्तरं भवति। तत्र सम्यक् इति अव्ययशब्दद्वारा उत्तरमस्ति। सम्यक् अव्यय शब्द अस्ति तर्हि विभक्ति न भवति, किन्तु सामान्यरूपेण तृतीया विभक्तिः भवति। अस्तु, अग्रे चलामः। किमर्थम् इति शब्दः अस्ति, तत्र चतुर्थी विभक्तिद्वारा प्रश्नोत्तरं भवति। किमर्थम् अव्ययद्वारा भवति पठनार्थं, भोजनार्थं, लेखनार्थम् अथवा पठनाय, लेखनाय, भोजनाय। बालकः किमर्थं विद्यालयं गच्छति? बालकः पठनाय बालकः पठनाय विद्यालयं गच्छति। चतुर्थी विभक्ति। यदि चतुर्थी न आवश्यकी तर्हि पठनार्थम्, उत्तरद्वयम्, अथवा तो अर्थम् अथवा पठनाय, अतः चतुर्थी विभक्ति किमर्थम्। पंचमी विभक्ति यदि प्रश्न अस्ति तर्हि कुतः। भवान् कुतः आगच्छति? अहं ग्रामात् आगच्छामि। भवती कुतः आगच्छति? भवती विद्यालयात् आगच्छति वा? कुतः? विद्यालयात्। का विभक्तिः? पंचमी। अहं विद्यालयात् आगच्छामि अथवा अहं विद्यालयतः आगच्छामि इति भवति। मुख्य रूपेण अहम वदामि, सारांश स्मरणे भवतु। और भी कुछ चीजें हैं, उनको फिर कभी हम आगे पढ़ेंगे। संक्षेपेण एतावत्। एषः अपि मुख्य विषय, अतः किंचित विस्तारं कृतवान्। अग्रे षष्ठी विभक्ति कृते कस्य इति शब्दस्य प्रयोगः, कस्याः इति वा स्त्रीलिंगे प्रयोगः। तत्र एतत् ककारः नास्ति, सर्वनाम शब्देषु एव प्रयोगः आवश्यकः। अग्रे अस्ति सप्तमी विभक्ति। अत्र अव्ययद्वयम् अस्ति। भवान् कुत्र निवसति? अहं मार्शेल ग्रामे निवसामि। अहं गोवा प्रदेशे निवसामि। अहं भारतदेशे निवसामि। कुत्र? कुत्र इति शब्दद्वारा यदा प्रयोगः भवति तर्हि उत्तरं सप्तमी विभक्ति मध्ये भवति। का विभक्ति भवति? सप्तमी विभक्ति भवति। सुन्दरं, बहु उत्तमम्। अत्र स्मरतु, अहं यद् वदामि तद् मुख्यमस्ति आवश्यकं। मुख्यरूपेण उत्तरं सप्तमी विभक्ति, किन्तु यदा गच्छति इति क्रियापदस्य प्रयोगः भवति, भवान् कुत्र गच्छति? कुत्र इति गच्छति क्रियापद। भवान् कुत्र निवसति? भवान् कुत्र पठति? भवान् कुत्र वदति? भवान् कुत्र लिखति? भवान् कुत्र चिन्तयति? एतत् सर्वं सप्तमी विभक्ति। किन्तु गच्छति, कुत्र गच्छति? गच्छति इति प्रयोगः भवति तर्हि द्वितीया विभक्ति मध्ये उत्तरं भवति। भवान् कुत्र गच्छति? अहं विद्यालयं गच्छामि। भवान् कुत्र स्नाति? अहं नद्यां स्नामि। नद्यां, सप्तमी। किन्तु भवान् कुत्र गच्छति? अहं नदीं गच्छामि। नद्यां गच्छामि इति न। आप स्नान कहाँ कर रहे हैं? नद्यां, नदी में स्नान करो। किन्तु कुत्र गच्छति?
नदीम गच्छामि, नद्याम गच्छामि नहीं तो नदी के अंदर जा रहा हूं ऐसा अर्थ हो जाएगा। और नदी पर जा रहा हूं तो नदीम गच्छामि। तो गच्छति क्रियापद के साथ यदि कुत्र है तो द्वितीया विभक्ति, अन्यत्र सर्वत्र सप्तमी विभक्ति। स्पष्टम खलु? आम। अति तो नहीं हो रहा ना विषय, आपको ऊपर से तो नहीं जा रहा ना? नास्ति। अन्तिमः शब्दः अस्ति कदा। भवान् कदा उत्तिष्ठति, भवती कदा दन्तधावनं करोति, का विभक्तिः, किम् उत्तरं भवति? सप्तमी। सप्तमी। शिल्पा भवती कदा अल्पाहारं स्वीकरोति? अहम अल्पाहारं न स्वीकरोति। अहं सप्तवादने अल्पाहारं स्वीकरोमि। सप्तवादने का विभक्तिः? सप्तमी। संस्कृतवर्गः षड्वादने अस्ति, सार्धषड्वादने अस्ति, पंचवादने अस्ति, सप्तवादने अस्ति। सप्तमी विभक्ति वादने। कदा इति प्रयोगः भवति। तो फिर से एक बार, किम और कति में प्रथमा द्वितीया विभक्ति। सत्यम खलु? तृतीय विभक्ति कृते कः शब्दः प्रश्नवाचक शब्दः? कथम। कथम। चतुर्थी विभक्तिः? किमर्थम्। पंचमी विभक्तिः? सप्तमी विभक्तिः? कस्य। कुत्र, कुत्र तथा कदा। सत्यम खलु? ठीक है ना? हाँ। और षष्ठी विभक्ति कृते कस्य अथवा कस्याः। सम्यक अस्ति। ये सब हमने सातवें पाठ में ठीक है, वहां संक्षेप से पढ़ा, लेकिन विस्तार से। अस्तु, अग्रे अस्ति अष्टमः पाठः। पाठस्य नाम किम्? अष्टमः पाठः मम दिनचर्या। पाठ्यबिन्दुः कः? घटिका यन्त्रेण समयस्य ज्ञानं, घटिका यन्त्र। नवमः पाठः कः? नवमः पाठ विवेकयुक्तः। सुंदरम। पाठ्यबिन्दुः कः? अस्तातुः वर्तमानकालः। वर्तमानकालः। सुंदरम। अस्तातुः वर्तमानकालः। पुनः भूतकाले प्रयोग परिवर्तनमपि अस्ति। अस्तिस्तः सन्ति, आसीत् आस्ताम् आसन्। सीताबेन रोटली बनाવો છો? અવાજ આવે છે? नहीं। ના તો અહીંયા સુગંધ આવે છે થેપલા બનાવવાની। સરસ। हाँ। नवमः पाठ अस्ति स्तः सन्ति और आसीत् आस्ताम् आसन्। वर्तमान काले अपि अस्ति, भूतकाले प्रयोग अपि। पूर्ण अस्ति अस्तातु, प्रथम पुरुष, मध्यम पुरुष, उत्तम पुरुष। वर्तमान कालः पूर्णः तथा भूतकालः अपि पूर्णः। प्रथम पुरुष, मध्यम पुरुष, उत्तम पुरुष। एक द्वि बहुवचनम्। सुंदरम। दशमः पाठः कः? दशमः पाठः वयं भारतीयाः। वयं भारत। पाठ्यबिन्दुः? वर्तमानकाले त्रिषु पुरुषेषु। अस्तातुः वर्तमान काले त्रिषु पुरुषेषु। नवम तथा दशम पाठ समान पाठ्यबिन्दुः अस्ति। सुंदरम। एकादशः पाठः कः? विद्यालयः। सुंदरम। हाँ। एकादशः पाठः विद्यालयः। द्वादशः पाठः कः? विशेष क्रियापदा करोति। कः पाठः अस्ति? द्वादश पाठः कः? गीतानि शृणोमि। द्वादश पाठः अस्ति। शृणोति, ददाति, करोति। विशेष। त्रयोदश पाठः
त्रयोदशः पाठः वस्त्राणि क्रीणामि प्राणी क्रीणामि अत्रापि विशेषक्रियापदम् अत्रापि विशेषक्रियापदम् अधुना केवलं प्रश्नं मनसि स्थापयामि। आपके मन में एक प्रश्न छोड़ रहा हूँ। विशेष क्रियापदानि कति सन्ति, कानि कानि, कौन कौन से हैं और कितने हैं, स्मरन्तु, उत्तरं मा वदन्तु। अधुना चिन्तनार्थं स्थापयामि। अस्तु, चतुर्दशः पाठः कः? चतुर्दशः पाठः सुन्दर। पञ्चदशः पाठः कः? वीरांगना लक्ष्मीबाई पञ्चदश लक्ष्मीबाई अस्ति वा? आम सर चतुर्दशः उपदेशः लोट लकारः, पंचदशः वीरांगना लक्ष्मीबाई। षोडशः पाठः ग्रीष्मावकाशः भूतकालः च लङ्लकारस्य पाठद्वयम्। सप्तदशः पाठः कः? कोणार्कः। वयं कोणार्कदर्शनाय गतवन्तः। तत्र किं किम् अभवत् सर्वं वर्णनं सम्मुखे आगच्छति। पाठं सम्यक् पठामः तर्हि। अष्टादशः पाठः कः? राणा प्रतापः संकल्पं कुर्वन्ति, देशं स्वतन्त्रं करिष्यामः। तदर्थं किं किं करिष्यामः? यदि भवान् राज्यं त्यक्ष्यति तर्हि वयमपि सुखसाधनानि न प्रयोक्ष्यामः। अस्तु, उत्तमं। भविष्यकालस्य कृते संकल्पः अस्ति महाराणा प्रतापः। राणा प्रतापः इति सप्तदशः पाठः। अष्टादशः पाठः कः? अष्टादशः पाठः राणा प्रतापः। सुन्दरम्। पाठ्यबिन्दु भविष्यकालः। अष्टादशः राणा प्रतापः। नवदशः महिषूरपुरं प्रति प्रवासः। कः? पाठ्यबिन्दुः कः? विंशतिः पाठः कः? गुरुकुलम प्रत्ययः। पाठ्यबिन्दुः तुमुन् प्रत्ययः। गुरुकुलम तुमुन् प्रत्ययः। पठितुं छात्राः आगच्छन्ति। केचन शास्त्राणि पठितुं, केचन शस्त्राणि शस्त्रविद्यां प्राप्तुं, तुमुन् प्रत्ययः। सुन्दरम्। एकविंशः पाठः कः? जन्तुशाला हाँ, तृतीया विभक्ति पाठ्यबिन्दुः अस्ति। लोकयानेन आगच्छन्ति, पद्भ्यां गच्छन्ति। वानरः नेत्राभ्यां कुतूहलेन पश्यति। तृतीया विभक्त्याः प्रयोगः। यदि सम्यक् पठामः पाठं तर्हि सर्वाणि वाक्यानि स्मरामः। सुन्दरम्। अग्रे अस्ति द्वाविंशः पाठः कः? हाँ, जनाः काशीं किमर्थं गच्छन्ति? उत्तराणि सन्ति। सुन्दरम्। भ्रमणाय, विश्वनाथ दर्शनाय, गंगा दर्शनाय, शिक्षाय, अनुसंधानाय च काशीम् आगच्छन्ति। सुन्दरं। स्मरन्ति खलु सर्वमपि? उत्तमम्। अग्रे अस्ति त्रयोविंशः पाठः कः? आश्रमः त्रयोविंशः पाठः। सुन्दरम्। पञ्चमी विभक्त्याः किमपि वाक्यं स्मरन्ति वा? आश्रमे कः कस्मात् न बिभेति? छात्रः न शुनकात् बिभेति बिडालः।
न बिडालात् बिभेति मूषकः। बिभेति मूषकः। सुन्दरम्। आचार्यात् शिष्याः पठन्ति, उपाध्यायात् पठन्ति। पंचमी विभक्ति पठनार्थे मुनिवरात् उपदेशं शृण्वन्ति। शृण्वन्ति। सुन्दरम्, उत्तमम्। चतुर्विंशः पाठः कः? संस्कृत भाषा षष्ठी विभक्ति। षष्ठी विभक्ति संस्कृत भाषा। एकं वाक्यं स्मरन्ति वा पाठस्य किमपि? भारतस्य प्राचीनभाषा संस्कृतम्। सुन्दरं। संस्कृतस्य व्याकरणम् वैज्ञानिकमस्ति। सुन्दरं। संस्कृतभाषा अतीव मधुरा अस्ति। सुन्दरं। संस्कृतस्य व्याकरणम् अथवा संस्कृतभाषायाः व्याकरणम् अति प्राचीनम्, अति प्राचीनमपि अस्ति, वैज्ञानिकमपि अस्ति। सुन्दरं। संस्कृतस्य संस्कृतभाषायाः षष्ठी विभक्ति। एतस्मिन् पाठे वयं षष्ठी विभक्ति विषये पठितवन्तः, संस्कृत षष्ठी विभक्त्याः प्रयोगं पठितवन्तः। अन्तिमः पाठः पञ्चविंशः पाठः। कः पाठः? एकः उत्तमः छात्रः अस्ति। मम गृहम् इत्यतः यात्रां प्रारम्भं करोति। कः करोति? उत्तमः छात्रः। अग्रे गच्छति, वयं मिलामः। वयं मिलामः तर्हि अहम् उत्तमः छात्रः, एतौ सज्जनौ रामसोमौ। चतुर्थः पाठः। भ्रमणार्थं कदा गच्छन्ति? वर्षाकाले गच्छन्ति। प्रथमं स्थानं किं? मथुरा यात्रा। तत्र गच्छन्ति, मथुरां पश्यन्ति, प्रश्नोत्तराणि कुर्वन्ति खलु? सप्तमः पाठः। समयं पश्यन्ति, दिनचर्यां पश्यन्ति, विवेकपूर्वकं भ्रमणं कुर्वन्ति। सत्यं खलु? एवमपि किञ्चित् कथानकद्वारा अपि स्मरणं कर्तुं शक्नुवन्ति। कुत्र कुत्र गच्छन्ति, किं किं पश्यन्ति, आश्रमं गच्छन्ति, संस्कृतभाषां पठन्ति, रथयात्रां कुर्वन्ति, गृहम् आगच्छन्ति। मम गृहम्। एकं चक्रं पूर्णं। कर सकते ऐसा कुछ? हाँ, छोटे से कथानक से पूरी पुस्तक का सारांश समझ में आएगा और पाठ का पुनः स्मरण भी हो जाएगा। तो मैंने आपको थोड़ा सा एक संकेत दिया है इस आज के प्रथम वर्ग में। पीछे का जो है पूरा अभ्यास आपको कंठस्थ होना चाहिए। याद नहीं है तो कम से कम मस्तिष्के तु भवतु। हमने 4 तरह के शब्द पढ़े थे। कौन कौन से 4 शब्द स्मरन्ति वा? अकारांत पुल्लिंग, हाँ, अकारांत स्त्रीलिंग, दीर्घ इकारांत स्त्रीलिंग, अकारांत नपुंसकलिंग। सुंदरम, ठीक है ना? तो ये शब्द हमने पढ़े थे। अकारांत पुल्लिंग, आकारांत स्त्रीलिंग, ईकारांत स्त्रीलिंग और अकारांत नपुंसकलिंग। वयं कति सर्वनाम शब्दान् पठितवन्तः स्मरन्ति वा प्रमाणपत्र पाठ्यक्रमे? पंच। संख्यां मास्तु। एतद् तद् किम किम अस्मद् युष्मद् सर्वान् हाँ, एतद् तत् किम अस्मद् युष्मद् और भवत्। हाँ, तो पहले जो 6 पाठ है, पहले जो 6 पाठ प्रारंभे षट् पाठा सन्ति, तत्र वयं षट् सर्वनाम शब्दान् एव पठितवन्तः। शुरू के 6 पाठों में हमने 6 सर्वनाम शब्द ही पढ़े हैं क्रियापदों के साथ साथ, ठीक है। और चतुर्विधाः शब्दाः सन्ति। सुंदरम। कानिचन क्रियापदानि अपि वयं पठितवन्तः। तत्र विशेष क्रियापदानि कानि? कः कः जानाति वा? विशेष क्रियापद कितने और कौन कौन? रेखा महोदय अनुमतिः अस्ति। वयं 5 निमेषेषु वर्गं सम्पन्नं कुर्मः, किन्तु गन्तुम् इच्छति अनुमतिः अस्ति। अस्ति, ददाति, गृह्णाति, क्रीणाति,
शृणोति शक्नोति जानाति जानाति शृणोति शक्नोति जानाति सुन्दरम्। अस्तु, एकं क्रमं वदामि अहम्। अस्ति प्रथमः अस्ति अस्ति। सुन्दरम्। अधुना त्रीणि क्रियापदानि स्मरतु। जानाति जानाति पहले जानता है। क्रीणाति गृह्णाति पर्याप्तम्। पहले अस्ति, कोई वस्तु है, अस्ति, तस्य विषये जानाति, उसको जानता, जानाति तर्हि क्रीणाति, उसको खरीदता है, और क्रीणाति तर्हि गृह्णाति। पहले है, उसको जानता है, खरीदता है, और खरीदने के बाद उसको गृह्णाति, लेता है या पकड़ता है। चत्वारि क्रियापदानि। इतोपि करोति करोति ददाति शृणोति शक्नोति। हाँ, जानाति क्रीणाति और गृह्णाति समानानि सन्ति। आति एवं करोति शृणोति शक्नोति। करोति में थोड़ा सा भेद है किंतु समानम अस्ति प्रायः। करोति शृणोति शक्नोति त्रीणि, तथा अंतिमम अस्ति ददाति। तर्हि एतानि अष्ट क्रियापदानि विशेष क्रियापदानि सन्ति। इनके वर्तमान काल के रूप सबको याद होने चाहिए कम से कम। भूत भविष्य और लोट लकार भी हो तो बहुत अच्छी बात है। नास्ति तर्हि वर्तमान कालः तु आवश्यकः, लट् लकारः तु। अन्यानि अपि क्रियापदानि सन्ति, तेषां विषये अपि किञ्चित् पुनरभ्यासं कुर्मः। तो आगामी वर्गस्य सूचनाम् अहं समूहे ददामि, कथं कुर्मः कदा कुर्मः इति। किन्तु अद्यतनः वर्गः सम्यक् अभवत् वा? सर्वेषां कृते कष्टकरः तु नास्ति? पुनरावर्तने सर्वं सरलम् अस्ति खलु? अस्तु, तर्हि किं कुर्वन्तु, एकवारं वाक्यव्यवहारपुस्तकस्य, वाक्यविस्तरपुस्तकस्य तथा वर्णमालापुस्तकस्य वर्णानुक्रमं पठन्तु। वर्णानुक्रमणि को पढ़ लीजिए, ठीक है। और लगभग हम परसों वर्ग रखेंगे, कल का वर्ग नहीं रहेगा, कल दूसरे वर्ग है। तो श्वः वर्गः न भविष्यति, परश्वः विषये अहं सूचयामि। तो प्रायः परश्वः वयं कुर्मः। सम्यक् अस्ति? पर्यन्तम् एक 5 मिनट का काम है वर्णमाला पुस्तक की वर्णानुक्रमणि, और 5 से 7 मिनट, अधिकतम 10 मिनट का काम है वाक्य विस्तरस्य वर्णानुक्रमणि। कुल 15 मिनट में 2 पुस्तक आप बहुत आराम से हंसते खिलते पूरा कर सकते हैं। और बाद में फिर 15 से 20 मिनट में वाक्य व्यवहार पुस्तक की कम से कम प्रथमः स्तबकः, द्वितीयः स्तबकः, इतना आप कीजिए। करना चाहे तो तृतीय, चतुर्थ, पंचम और षठ स्तबक भी कर सकते, तो इतना कीजिए। प्रथम और द्वितीय स्तबक, पहले पाठ में क्या है, दूसरे में क्या है, पांचवें छठे, और फिर द्वितीय स्तबक के तीनों पाठों में क्या क्या पढ़ा है, तो ये आप कीजिए। थोड़ा सा पुनरावर्तन हो जाएगा, आपको थोड़ा सा उससे जो पीछे पढ़ा हुआ याद रहेगा। तो जब नए विषय में हम आएंगे तो आपको कठिनाई नहीं होगी, और कोई विषय को समझना भी बहुत आसान हो जाएगा। तो अत्रैव वयं वर्गं सम्पन्नं कुर्मः। शांति मंत्रं वदामः। किमपि प्रश्नोत्तरं वा आवश्यकम् अस्ति तर्हि वयम् अनन्तरं किञ्चित् कालं चर्चां कुर्मः। सम्यक् उपविशामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। नमो नमः। धन्यवादः। नमो नमः महोदय, शुभरात्रि। स्वागतम स्वागतम। शुभरात्रि। नमो नमः। शुभरात्रि। नमो नमः। शुभरात्रि। शुभरात्रि। नमो नमः। शुभरात्रि। नमो नमः। शुभरात्रि। शुभरात्रि। नमो नमः। नमो नमः। रमेश महोदय स्वागतम। शुभरात्रि। एक मिनट, रिकॉर्डिंग स्थगितं करोमि अहम्।
प्रज्योत महोदय। एक क्षणम्। महोदय अस्ति वा? आम् अस्मि, एकक्षणं रेकार्डिङ्ग् स्थगितं करोमि, तत् न भवति अत्र। एकक्षणम् अक्षय महोदय।